मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपदञ्च म अर्थञ्च म अर्थिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे ओम शंच मे मयश्च मे प्रियं च मेनु कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे अन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे वृथोश्च मे सीरञ्च मे लयश्च मे अर्थञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे दीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे हेनञ्च मे शूषा च मे सुजनञ्च मे ऊर्च मे सुनृता च मे भयश्च मे रसश्च मे घृतञ्च मे सख्धिश्च मे सपीतिश्च मे ऋषिश्च मे वृष्टिश्च मे जैत्रं च मा उद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कुयवाश्च मे नञ्च मे क्षुच्च मे विरीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे खल्वाश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्णपच्यं च मे कृष्णपत्स्यञ्च मे क्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च म इंद्रश्च मे सोमश्च म इंद्रश्च मे सविता च म इंद्रश्च मे सरस्वती च म इंद्रश्च मे उषा च म इंद्रश्च मे बृहस्पतिश्च म इंद्रश्च मे मित्रश्च म इंद्रश्च मे वरुणश्च म इंद्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे अश्विनौ च इन्द्रश्च मे मरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्ष इन्द्रश्च मे द्यौश्च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मे अन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मार्तुग्रहाश्च मे दिग्राह्याश्च इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे आत्मीवतश्च मे हार्योजनश्च मे विघ्नश्च मे बर्हिश्च मे वेदिश्च मे धृष्णियाश्च मे शुचश्च मे त्यवसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धेशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृच्च माधवनीयश्च म अग्निध्रञ्च मे हविर्धानं च मे गृहाश्च मे सदश्च मे गृढास्याश्च मे पचताश्च मे वृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुला योधिश्च मे यज्ञेन कल्पन्ता मृत्य मे सामच मे स्तोमश्च मे जुश्च मे दीक्षा च मे तपश्च मार्तश्च मे व्रतञ्च मे होरात्रयोर्विष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाच्च मे दित्योहि च मे पंचाविश्च मे पंचावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे पष्टवाच्च मे पष्टौहि च मे उक्षा च मे वसा च मे ऋषभश्च मे वेहच्च मे नट्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुष्प्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पंच च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश मे त्रिंशतिश्च विंशतिश्च मे मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे वाचश्च प्रसवश्च पितश्च कृतश्च शवश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च बौवनश्च भुवनस्याधिपतिश्च इडादेवहोर्मनोर्यज्ञनिर्बृहस्पतिरुद्धामदानि सिगुं सिषद्विश्वे देवाः सूक्तवाच हृदयमातर्मामा हिगुंसि
मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासं शुश्रूषेण्यां मनुष्येभ्यस्तं देवावन्तु शोभायै पितरोर्मदन्तु ओम शांति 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 सदाशिवो यजमानस्य सर्वापमृत्युर्नस्य तायुर्वर्धतां दीर्घमायुः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्त्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ओम जातवेदसे दुनवामसोमवराति यतो निदहाति वेदः नः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुलान उर्वी भवा तोकायतनयाय सिंयो विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननावातुरिदाति परुषे अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूना मृतनाजितगुं सहमानमुक्रमग्निगुं हवेम परमात्सथस्थातो नः परिषदति दुर्गाणि विश्वाक्षामर्देवो अतिदुरितात्यग्निः रत्नोषिकमीट्यो अध्वरेषु धनाच्च होतानव्यश्रत्सि मां च अग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयजोनिषिक्तन्तवेन्द्र विष्णोरनो सञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि न दुर्गे प्रचोदयात् ॐ सहना भवतु सह नौ भुनक्तु सह वीर्यङ्करवावहि तेजस्विनावधीतमस्तु मा दिग्विषावहि ॐ शान्तिः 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 ॐ तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् षण्णोस्तद्विपदे चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्चभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौदयः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वन्यक्रमतु शासनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः जातोऽत्यरिच्यत पश्चात् भूमिमधो पुरः पुरुषेण हविषा देवा यज्ञमतन्वता तस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवायद्यज्ञं तन्वानाः अबध्नन् पुरुषं वशो तं यज्ञं बर्हिषि प्रौक्षन्नो पुरुषं जातमकृतः तेन देवाय जन्ता साध्यार्हयश्च ये तस्मात् यज्ञात् सर्वहुतः संहृतं शताच्यो असोगुस्तागुश्चक्रे वायव्यान्नो अन्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः अतः सामानि जिग्निरे दागुंसि जग्निरे तस्मात् यजस्तस्मात् जायत तस्मादस्व जायन्त एके च भयादत
कृतः गावो हजग्निरे तस्मात् तस्माज्जाता जावयः पुरुषं यदधुः मेधाव्यकल्पयन् खं किमस्य कौ बाहु ऊरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः गुरु तदस्य यद्वैस्यः तद्भ्यागुं श्रोत्रो अजायत चन्द्रमा मनसो जातः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत अभ्यासीदन्तरिक्षम् शीष्णोद्यौ समवर्तत अभ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते तत्र पूर्वे साध्याः सन्ति देवाः अध्यस्तम्भोतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्यत्पष्टा विदधद्रूपमेति पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चिरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेद्ध आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः मोर्चाय ब्राह्मये कृतं ब्राह्मणं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः सन्वसे श्रीष्ठ्यते लक्ष्मीस्य पत्न्यौ अहोरात्रे पार्श्वे क्षत्राणि रूपौ अस्मिन् इष्टं मनिषाण मनिषाण सर्वं मनिषाण संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्थिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजो नास्तु द्विपदे शं चतुष्पदे ओम शांति शांति शांतिः श्री गंगा पार्वती समेत अनंत भोगेश्वर स्वामी देवताभ्यो नमः वामदेवाय नमः इति स्नानं समर्पयामि అనంత భోగేశ్వరుడికి స్వామి వారికి స్నానం పూర్తయినది. తర్వాత అలంకార సేవ జరుగుతోంది స్వామి వారికి. అనంతరం స్వామి వారికి అష్టోత్తర శతనామావళితో స్వామి వారికి అర్చన జరుగుతుంది. ओम అనంత భోగేశ్వర స్వామి దేవతాభ్యో నమః. समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः यज्ञोपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि ఓం నమోస్తు సర్పేభ్యో ఏకే చ పృథివీ మనో ये अंतरिक्षे दिवितेभ्यः सर्पेभ्यो नमः అనంత భోగేశ్వర ఇది సర్పాభరణాని సమర్పయామి. रुद्र रुद्र दया सिंधो रुद्राक्षालंकृति प्रिया భద్రమూర్తే ప్రభో స్వామిన్ పాహి మాం పరమేశ్వర. गंगा पार्वती समेत अनंत भोगेश्वर स्वामी देवताभ्यो नमः इति रुद्राक्षमालां समर्पयामि రాజాధిరాజాయ ప్రసహ్య సాహినే नमो वयं वै श्रवणाय कुर्महे తమే కామాన్ కామకామాయ మహ్యం कामेश्वरो वै श्रवणो ददातु వీరాయ వైష్ణవనాయ महाराजाय नमः అనంత భోగేశ్వర ఇది రాజమకుటాని సమర్పయామి. ओम श्रीगंधं घनसार कुंकुमयुतं कस्तूरिका पूरितं कालेयेन हिमाम्बुना विरचितं पुष्पार्क संवासितं दिव्यं देव मनोहरं मणिमये पात्रे समारोपितं सर्वांगेषु विलेपयामि सततं मृत्युंजय श्री विभो అనంత భోగేశ్వర కాళాయ నమః శ్రీగంధం సమర్పయామి. బలవికరణాయ నమః అక్షతాని సమర్పయామి బలవికరణాయ నమః బిల్వదళాని సమర్పయామి త్రిగుణం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుషం
त्रिजन्म पाप संहारम् एकबिल्वं शिवार्पणो బిల్వదళాని సమర్పయామి. पुष्पैः पूजयामि बिल्वदलैः पूजयामि ఓం శివాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం పినాకినే నమః. ఓం శశిశేఖరాయ నమః. ఓం వామదేవాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం కపర్దినే నమః. ఓం నీలలోహితాయ నమః. ఓం శంకరాయ నమః. ఓం శూలపాణయ నమః. ఓం ఖట్వాంగినే నమః. ఓం విష్ణువల్లభాయ నమః. ఓం సిపివిష్టాయ నమః. ఓం అంబికానాథాయ నమః. ఓం శ్రీకంఠాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం భవాయ నమః. ఓం సర్వాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం సిద్ధికంఠాయ నమః. ఓం శివాప్రియాయ నమః. ఓం ఉగ్రాయ నమః. ఓం కపాలినే నమః. ఓం కామారయ నమః. ఓం అంధకాసురసూదనాయ నమః. ఓం గంగాధరాయ నమః. ఓం లలాటాక్షాయ నమః. ఓం కాలకాలాయ నమః. ఓం కృపానిధయ నమః. ఓం భీమాయ నమః. ఓం పరశుహస్తాయ నమః. ఓం మృగపాణయ నమః. ఓం జటాధరాయ నమః. ఓం కైలాసవాసినే నమః. ఓం కవచనే నమః. ఓం కఠోరాయ నమః. ఓం త్రిపురాంతకాయ నమః. ఓం వృషాంకాయ నమః. ఓం వృషభారూఢాయ నమః. ఓం భస్మోద్ధూళిత విగ్రహాయ నమః. ఓం సామప్రియాయ నమః. ఓం స్వరమయాయ నమః. ఓం త్రయీమూర్తయే నమః. ఓం మనీశ్వరాయ నమః. ఓం సర్వజ్ఞాయ నమః. ఓం పరమాత్మనే నమః. ఓం సోమ సూర్యాగ్నిలోచనాయ నమః. ఓం హవిషే నమః. ఓం విఘ్నమయాయ నమః. ఓం సోమాయ నమః. ఓం పంచవక్త్రాయ నమః. ఓం సదాశివాయ నమః. ఓం విశ్వేశ్వరాయ నమః. ఓం వీరభద్రాయ నమః. ఓం గణనాథాయ నమః. ఓం ప్రజాపతయ నమః. ఓం హిరణ్యరేతసే నమః. ఓం దుర్ధర్షాయ నమః. ఓం గిరీశాయ నమః. ఓం గిరిజాయ నమః. ఓం అనఘాయ నమః. ఓం భుజంగ భూషణాయ నమః. ఓం భర్గాయ నమః. ఓం గిరిధన్వనే నమః. ఓం గిరిప్రియాయ నమః. ఓం కృత్తివాస్య నమః. ఓం పురారాతయ నమః. ఓం భగవతే నమః. ఓం ప్రమథాధిపాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం సూక్ష్మతనవే నమః. ఓం జగద్వ్యాపినే నమః. ఓం జగద్గురవే నమః. ఓం వ్యోమకేశాయ నమః. ఓం మహాసేనజనకాయ నమః. ఓం చారు విక్రమాయ నమః. ఓం రుద్రాయ నమః. ఓం భూతపతయ నమః. ఓం స్థానవే నమః. ఓం మహిర్బుద్ధ్యాయ నమః. ఓం దిగంబరాయ నమః. ఓం అష్టమూర్తయ నమః. ఓం అనేకాత్మనే నమః. ఓం సాత్వికాయ నమః. ఓం శుద్ధ విగ్రహాయ నమః. ఓం శాశ్వతాయ నమః. ఓం